मृदुलमुकुन्दः काशीं गच्छति मृदुलमुकुन्दस्य जननीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पौत्र्या पुत्र काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र मित्रस्य मित्र मित्रस्य शुनक काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं पुच्छस्य केश काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं पुच्छस्य केश काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं पुच्छस्य केश केशस्य गन्धः काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं पुच्छस्य केश केशः गन्धः काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः पुत्री पुत्र्या पुत्र पुत्रस्य मित्र मित्रस्य शुनक शुनकस्य पुच्छं पुच्छस्य केश केशस्य गन्धः काशीं गच्छति मुकुन्दस्य जननी जनन्याः अम्बा अम्बायाः